శ్రీరామ రక్షాస్తోత్రము. చరితం రఘునాథస్య శతకోటి ప్రవిస్తరం ఏకైకమక్షరం ప్రోక్తం మహాపాతకనాశనం. చరితం రఘునాథస్య శతకోటి ప్రవిస్తరం ఏకైకమక్షరం ప్రోక్తం మహాపాతకనాశనం. ధ్యాత్వా నీలోత్పలశ్యామం రామం రాజీవలోచనం జానకీ లక్ష్మణోపేతం జటామకుటమండితం. శాసితోనధనుర్భానపాణిం నక్తం చరాంతకం స్వలీలయా జగత్ప్రాతుమావిర్భూతమజం విభుం. రామరక్షాం పఠేత్ ప్రాజ్ఞః పాపజ్ఞేయం సర్వకామదాం. శిరో మే రాఘవః పాతు పాలం దశరథాత్మజః. కౌసల్యాయో దృశో పాతు విశ్వామిత్రః ప్రియః శృతిः. ఘ్రాణం పాతు ముఖత్రాతా ముఖం సౌమిత్రివత్సలः. జిహ్వా విద్యానిధిః పాతు కంఠం భరతవందితః. స్కందౌ దివ్యాయుధః పాతు భుజౌ భగ్నేశకార్ముకः. करौ सीतापतिः पातु हृदयं जामदग्नजित्. मध्यं पातु करध्वंसी नाभिं जाम्बवदाश्रयः. सुग्रीवे सह कटी पातु शक्तिनी हनुमत्प्रभुः. ऊरूरगोत्तमः पातु रक्षः कुलविनाशकृत्. जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः. पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः. एतां रामबलोपेतं रक्षां यः सुकृते पठेत् स चिरायुः सुखी पुत्रे विजयी विनयी भवेत्. पातालभूतलव्योमचारिणश्छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः. रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति. जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्ताः सर्वसिद्धयः. वज्रपञ्जरनामेधं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम्. आदिष्टवान् यदा स्वप्ने राम रक्षामि माम् अरः तथा लिखितवान् प्रातः प्रबुद्धो बुद्धकौशिकः. आरामः कल्पवृक्षाणां विरामसकलापदाम् अभिराम श्रीलोकानां रामः श्रीमान् स नः प्रभुः. तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चेरकृष्णाजिनाम्भरौ. फलमूलासिनौ धान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैच्छौ भ्रातरौ रामलक्ष्मणौ. शरण्यो सर्वसत्त्वानां श्रेष्ठो सर्वधनुष्मतां रक्षकुलः नियन्तारौ त्रायेतां नो रघोत्तमौ. आतस्सज्जधनुषा वेगस्पृशा वक्षया सुगनिषङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणावग्रतः पदि सदैव गच्छताम्. सनद्धः कवची खड्गे चापभानधरो युवा गच्छन् मनोरथानाच्च रामः पातु स लक्ष्मणः. रामो दाशरथसूरो लक्ष्मणानुचरो बली. काकुत्सः पुरुषः पूर्णः कौसल्येयो रघोत्तमः. वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः. जानकीवल्लभः श्रीमान् अप्रमेयपराक्रमः. इच्छेतानि जपे नित्यं मद्भक्तः श्रद्धयान्वितः
अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दूर्वाधरश्यामं पद्माक्षं पीतावाससं स्तवन्ति नाम विद्धैर्वर्णते संसारिणो नराः रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ वचसा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम् लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयोधमुख्यं श्रीरामदूतं शरणं प्रपद्ये गूढं तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाकं वन्दे वाल्मीकिकोकिलम् आपदामपात्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भज्जनं भवभीजनामज्जनं सुखसम्पदां तज्जनं यमदूतानां राम रामेति गज्जनं रामो राजमणि सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमो रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर रामो राजमणि सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमो रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम ततुल्यं रामनाम वरानने।